अथ श्रीविजयीन्द्रस्तोत्रम्। श्रीमध्वजयराजेन्द्र विभुदेन्द्रार्यवंशजम् सुरेन्द्रकरसञ्जातं विजयीन्द्रगुरुं भजे। नये शब्दमये पूर्वनये वेदशिरश्चये न्याये च चतुराध्याये धिये काव्यविशुद्धये। षड्वारं व्यासराजेन्दुमुखात् श्रुत्वा विशेषतः मध्वशास्त्रार्थसारं तो व्याचक्षाणं निजां प्रति। नवकृत्वो न्यायसुधां व्यासतीर्थपयोनिधेः उद्गृत्य पीतवन्तं च नाकीन्द्रमिव सन्नुतम्। कहेन्द्रस्कन्धमारूढम् उपकूढं स्वजायया काडनं नारायणं प्रौढं भजमानं दृढं सदा। श्रीरामं हनुमत्कामं कामकोटिमनोरमं सव्यासं रक्षसां भीमं सेव्यमानं रघूत्तमम्। उपास्य नारसिंहं च सुपापीकृतपीडनम् अपास्य दूरतो धीरम् अपारमहिमाकरम्। जयप्रदं मन्त्रजातं जपन्तं जपतां वरम् जगन्नाथं जगद्ध्यां च निगतं जगतं गुरुम्। जितषड्वैनं मोदकारिणं दोषहारिणं कारणं सर्वविद्यानां शरणं चरणं जुषाम्। सदयं धीमयं ध्येयं सुखोपायं विनिर्भयम् पूतगायं गदापायं न जेयं विगतामयम्। जित्वा वादे वीरशैव गुरुं विसृतसम्मटम् अपहृत्येह संवासं कृतवन्तं सदां हितम्। दुर्वाद्यपेयरचितग्रन्थारण्यविनष्टये चतुस्सङ्ख्याधिकशतग्रन्थादीनां प्रचोदकम्। चतुष्षष्टिकलाविद्या पूर्णमेयमिति विद्मति राजमार्गे घोष्यमानं श्रीमध्वमतवर्तनम्। सुन्दरे कुम्भकोणाख्ये पुरे मन्दिरसन्निभे वृन्दावने राजमानं सेवकानां सुरद्रुमम्। समुद्रं चोर्ध्वपुण्ड्राङ्गं समुद्रं सुगुणैरलं सुभद्रं वचसां नित्यं विनिद्रं विकसन्मुखम्। तातपादिजं दुःखं दिक्कुर्वन्तं धियाधिकं तपन्तं मनसा मुख्यं गुर्वन्तं सुधियां सुखम्। यद्बृन्दावनतीर्थस्य पावनं पापविमोचनं नयनं पुण्यराशीनामयनं सम्पदां च तम्। सुरधेनोरिवानेकसेवकेष्टसुवर्षिणम् प्रपद्ये राघवेन्द्रार्य गुरोरपि परं गुरुम्। विजयीन्द्रगुरुस्तोत्रं तद्भक्तेन कृतं हृदा यः पठेत् स भयान्मुक्तः सर्वत्र विजयी भवेत्। भक्तानां मानसा भोज भानवे कामधेनवे नमतां कल्पतरवे विजयीन्द्रगुरवे नमः। वचः श्रीतुलसीमाला सेतुमाधवनिर्मिता गुरुणा विजयीन्द्रेण त्रियतां सुगृणे हृदि। इति श्री लक्ष्मीनरसिंहसुत श्री सेतुमाधवकृत श्री विजयीन्द्रस्तोत्रं सम्पूर्णम्।